यारूढाय नमः ओं हयारूढाय नमः ओं महेश्वराय नमः ॐ नानाशस्त्रधराय नमः ओम् अनर्थाय नमः ॐ नानाविद्याविशारदाय नमः ओं नानारूपधराय नमः ॐ वीराय नमः ॐ नानाप्राणिनिसेवकाय नमः ॐ भूतेशाय नमः म् भूदिदाय नमः ॐ भृत्याय नमः ओम् भुजङ्गाभरणोत्तमाय नमः ॐ इक्षुधन्विने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ओम् महाप्रभवे नमः ओम् मायादेवीसुताय नमः ॐ मान्याय नमः ॐ महानीताय नमः ओम् महागुणाय नमः ओम् महाशैवाय नमः वोम् महारुद्राय नमः ॐ वैष्णवाय नमः ओम्